महाकवि कालिदासः। बुद्धिशून्यवान् कश्चन ग्रामीणः बालको आसीत् कालिदासः इति बह्व्यः कथाः वर्तन्ते। तं काचन पण्डिता युवती विवाहः कृतवती। सामान्यबुद्धिः अपि नास्ति तस्य इति अवगम्य सा तं गृहात् परित्यजति। एवं दुःखितो भूत्वा भ्रमित्वा सः एकस्याः वृद्धामहिलायाः वचांसि श्रुत्वा काळीभगवतीं प्रार्थयितुं समागतवान्। तत्समये मन्दिरे भगवत्याः अभावे सति सः स्वयमेव अन्ते प्रविश्य कवाटस्य बन्धनं कृतवान्। भगवत्याः प्रत्यागमनात् परम् अन्ते कः इति प्रश्ने सति सः बहिर्का इति प्रतिप्रश्नं पृष्टवान्। बहिः काळी इति भगवत्याः उत्तरप्रदानात् परम् अन्ते दासः इति तस्य प्रत्युत्तरम् आगतम्। तस्मै प्रसन्नवती महाकाली ज्ञानस्य प्रारम्भः प्रसादरूपेण दत्तवती। विद्यारम्भः काळीप्रसादात् जातः इत्यतः एव कालिदासस्य कृतयः प्रख्यातः जातः इति विश्वासः। काळीप्रसादात् पण्डितो भूत्वा गृहं प्रति प्रत्यागतवान् कालिदासः। तदा पत्नी अस्ति कश्चित् वागर्थः इति पृष्टवती। अर्थात् प्रत्यक्षज्ञानं प्राप्तं वा इति। अतः एव स्वीयकृतित्रयाणाम् आरम्भे पदत्रयाणां योजना कृता। यथा कुमारसम्भवस्य मङ्गलाचरणे अस्ति इति, मेघदूतस्य प्रारम्भे कश्चित् इति, एवमेव रघुवंशस्य प्रारम्भे वागर्थाविव इत्यादिभिः पदैभिः आरभ्यते। कविकुलगुरुः कालिदासः भारतीयकविषु श्रेष्ठः प्रथमगणनीयश्च वर्तते। कालिदासस्य जन्मस्थानविषये मतभेदाः वर्तन्ते। अस्य काव्यरचनाचातुर्यं दृष्ट्वा तत्तुल्यः कविः कोऽपि नासीदिति केनचित् कविना उक्तम्। यथा पुराकवीनां गणनाप्रसङ्गे कनिष्ठिकाधिष्ठितकालिदासः अद्यापि तत्तुल्यकवेरभावात् अनामिका सार्थवती बभूव इति। काव्यानि अभिज्ञानशाकुन्तलं, माळविकाग्निमित्रं, विक्रमोर्वशीयम् इत्यादि त्रीणि नाटकानि। रघुवंशं, कुमारसम्भवश्चेति महाकाव्यद्वयं। मेघदूतमिति सन्देशकाव्यं, ऋतुसंहारमिति खण्डकाव्यमपि अनेन महाकविना विरचितं वर्तते। अस्य रचनाकौशलं यथा पद्यरचनायां भवति तथैव नाटकेष्वपि वर्तते। स्वीय उपमाप्रयोगचातुर्यं दृष्ट्वा काव्यसंसारे अयम् उपमाकालिदासः इति नाम्ना प्रख्यातः जातः। प्रसिद्धमेकम् आभाणकम् उदाहरणत्वेन वर्तते। यथा सञ्चारिणी दीपशिखेव रात्रौ यं यं व्यतीयाय पतिंवरा सा नरेन्द्रमार्गाढ्य इव प्रभेते विवर्णभावं ससभूमिपाल इति। कालिदासस्य प्रकृतिवर्णनाचातुरी। कालिदासेन स्वीयकृतिषु प्रकृतिः मानवसहचारीरूपेण वर्णिता। यदा तस्य कथापात्राणि तुष्यन्ति तदा प्रकृतिः अपि प्रफुल्ला भवति। यदा तस्य पात्राणि दुःखितानि भवन्ति तदा प्रकृतिः अपि खिन्ना भवति। यथा अभिज्ञानशाकुन्तले
चतुर्थो अङ्गे शकुन्तला कण्वाश्रमं त्यक्त्वा पतिगृहं प्रयाति। मयूरादि आश्रमस्थमृगाः वृक्षलतादयः अपि सर्वे शोकग्रस्ताः सञ्जाताः इति वर्णितो वर्तते। उद्गलितदर्भकवला मृगाः परित्यक्तनर्तना मयूराः अपसृतपाण्डुपत्रा मुञ्चन्त्यश्रूणीवलताः इति। कुमारसम्भवमहाकाव्यस्य आरम्भे भारतस्य सौन्दर्यभूमेः हिमालयस्य वर्णना भवति। प्रसिद्धः श्लोकोऽयं वर्तते। अस्त्युत्तरस्यां दिशि देवदात्मा हिमालयो नाम नगाधिराजः पूर्वापरो तोयनिधिमगाह्य स्थितः पृथिव्यामिव मानदण्डः इति। एवं च रघुवंशमहाकाव्यस्य मङ्गलाचरणत्वेन प्रसिद्धोऽयं श्लोकः वर्तते। वागर्थाविव संवृत्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति। भारतस्य सम्पूर्णस्य प्रकृतेः वर्णनं कृतं वर्तते मेघदूतकाव्ये। अत्रत्य प्रथमश्लोकः कश्चिदिति पदेन आरब्धः। यथा कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः शापेन स्तङ्गमितमहिमा वर्षभोग्येन भर्तु यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु इति। काव्ये मानवमनसो अपि गम्भीरचित्रणं वयं पश्यामः। कालिदासः द्वितीयः शेक्स्पियर् इति मन्यते संस्कृतवाङ्मये।